उपमुख्यमन्त्री, आन्ध्रप्रदेशस्य उपमुख्यमन्त्री श्रीनिवासस्य प्रतिनिधिरूपेण अत्र आगतः इति अस्माभिः चिन्त्यते। तिरुपति श्रीनिवासः, सः न केवलं श्रीनिवासः परन्तु सः वेङ्कटकृष्णः, कृष्ण एव श्रीनिवासरूपेण तिरुपति मध्ये वर्तते। तादृश आन्ध्रप्रदेशात् उपमुख्यमन्त्री यथा उपेन्द्रः वर्तते तद्वत् उपमुख्यमन्त्री अत्र आगत्य एतादृश समारम्भे भागम् ऊढवान्। सः अन्यश्च सः कृष्णदेवराय वंशस्थः। अस्माकं विजयनगर कृष्णदेवराय महाराजा यः आसीत् तस्य वंशस्थः अस्माकं पवनकल्याणमहोदयः। अतः कृष्ण अनुग्रहस्य विशेषभाजनं पात्रम् इति वयं भावयामः। अस्मिन् सन्दर्भे पवनकल्याणमहोदयस्य अभिनवकृष्णदेवराय इति प्रशस्तिं वयं दातुम् उत्सुकाः। यथा कृष्णदेवरायः विजयनगरमध्ये सर्वसनातनधर्मस्य प्रतिष्ठां कृतवान्, व्यासराज अनुग्रहेण कृष्णदेवरायः यथा आदर्शराज्यं कृतवान् तथा अस्माकम् अभिनव कृष्णदेवराय महोदयः पवनकल्याणमहोदयः अस्माकं देशे सनातनधर्मरक्षणार्थं विशेषरूपेण यशस्वी भूयात् इति प्रार्थनां कृत्वा इदानीमेव सः कोटिगीतालेखनयज्ञस्य दीक्षामपि स्वीकृतवान्। सोऽपि भगवद्गीतालेखनयज्ञे पात्रं स्वीकृतवान्। ये ये भगवद्गीतालेखनयज्ञे पात्रं स्वीकृतवन्तः तेषां मनसः अभीष्टं सर्वदा फलति। अतः पवनकल्याणमहोदयस्यापि मनसः सङ्कल्पः परिपूर्णः भवतु, गीताचार्य अनुग्रहः विशेषरूपेण भवतु इति आशास्य इदानीं तेषाम् अभिनवकृष्णदेवराय इति प्रशस्तिं वयं श्रीकृष्णानुग्रहरूपेण ददामः।